ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अथ चतुर्थोऽध्यायः। मैत्रेय उवाच एतावदुक्ता विररामशङ्करः पत्न्यङ्गनाशं ह्युभयत्र चिन्तयन् सुहृद्दिदृक्षुः परिशङ्किता भवा निष्क्रामदी निर्विशदिद्धिदा अससा सुहृद्दिदृक्षा प्रदिखाददुर्मनाः स्नेहादृदत्यश्रुकलातिविह्वला भवं भवान्यप्रतिपूरुषं रुषा प्रदक्ष्यक्तीवैक्षदजादवे फदुः ततो विनिश्वस्य सती विहाय त्वं शोकेन रोषेण च दूयदा हृदा पित्रोरगात्स्त्रैण विमूढदीर्गृहान् प्रेम्णा आत्मनो य अधर्मदात् सतां प्रियः तामन्वगच्छन् हृदविक्रमां सतीम् एकां त्रिनेत्रानुचरा सहस्रशः सपार्शयदयक्षा मणिमन्मदाददयः पुरो वृक्षेन्द्रास्तरसागदव्यथाः तां सारिका कन्दुकदर्पणाम्बुज श्वेतातपत्रव्यजनस्रगादिभिः गीताय नैर्दुन्दुभिशङ्खवेणुभिः वृषेन्द्रमारोप्य विडङ्गिदाययुः ब्रह्मकोशोर्जितयज्ञवैशसं विप्रर्जिष्टुष्टं विबुधैश्च सर्वशः मृद्दार्वय काञ्चनदर्भचर्मभिः निसृष्टभाण्डं यजनं समाविशद तामागदां तत्र न कश्चानान्द्रिय द्विद्वानिदां यज्ञकृतो वयाजनः हृदे स्वसर्वै जननीं च सादराः प्रेमाश्रुकण्ड्यपरिशस्वर्जुर्मुदा सौन्दर्यसम्प्रश्नसमर्थवार्तया मात्रा च मादृश्व विसृभिश्च सादरं दत्तां सपर्यां वरमासनं च सा नादत्तपित्रा प्रतिनन्दिता सती अरुद्रभागं तमवेक्ष चाध्वरं पित्रा च देवे कृतकेळनं विभौ अनादृता यज्ञसदस्यधीश्वरी चुकोपलोगाद्निवदक्ष्यदीरुषा जगर्ह समार्ष विपन्नया गिरा शिवद्विषं धूमपदश्रमस्मयं स्वतेजसा भूतगणान् समुद्धितान् निगृह्य देवी जगद अभिशृण्वदः श्रीदेव्युपरुवाच न यस्य लोक अस्त्यशेषायन प्रिया स्तदा प्रियो देहभृदां प्रियात्मनः तस्मिन् समस्तात्मनि मुक्तवैरगे हृदे भवन्तं कथमप्रतीपयेत् दोषान् परेषां हि गुणेषु साधवो गृह्णन्ति केचिन्न भवादृशाद्विज गुणांश्च फल्गुणन् बहुलीकरिष्णवो महत्तमास्तेष्वविदद्भवानकम् नाशर्यमेदद्यदसल्सु सर्वदा महद्विनिन्दा गुणपात्मवादिषु शेष्यं महापुरुषपादपांसुभिः निरस्ततेजसु तदेव शोभनम् यद्यक्षरं नाम गिरेदिदं नृणां सकृत्प्रसङ्गादखुमाशु हन्ति तत् पवित्रकीर्तिं तमलङ्घ्य शासनं भवानको द्वेष्टि शिवं शिवेतरः यत्पादपद्मं महदामहन अलिभिः निवेशितं ब्रह्मरसासवर्तिभिः लोकस्य यद्वर्षदि चाशिज अर्थिन तस्मै भवान् द्रुह्यति विश्वबन्धवे किं वांसि वाक्यमवशं न विदुस्त्वदेन्ये ब्रह्मादयस्तमवकीर्य जडाश्मशाने तन्माल्यभस्मन्नृगराल्यवदस्पिशाचैः र्ये मूर्धभिर्ददति तचरणावसृष्टम् कर्णौ पिधाय निरयाद्य कल्प ईशे धर्माविदर्य श्रेणिभिर्न्यनृवरस्य माने छिन्द्यात् प्रसह्य रुषधी सन्तीतं प्रभुश्चेत् जिह्वामसूनपि ततो विसृजेत् स धर्मः अधस्तवोत्पन्नमिदं कळेबरं न धारयिष्ये शितिकण्डगर्हिणः जग्धस्य मोकाधिविशुद्धिमण्डनसो जुगुप्सिदस्योद्धरणं प्रचक्षते न वेदवेदाननुवर्तते मतिः
स्वयेव लोके रमदो महामुनेः यदा गतिर्देव मनुष्ययो पृथक् स्वयेव धर्म न परं क्षिपेत् स्थितः कर्म प्रवृत्तं च निवृत्तमप्युर्तं वेदे विविच्योभयलिङ्गमाश्रितं विरोधि तद्वकपतैककर्तरि द्वयं तदा ब्रह्मणि कर्म नर्चति मावपदव्यपिदरस्मदास्तिदा या यज्ञशालासु न धूमवर्त्मभिः तदन्न तृप्तैरः सुहृद्रीडिता अव्यक्तलिङ्गा अवधूतसेविताः नैतेन देहेन हरे कृतागसो देहोद्भवेनालमलं कुजन्मनां व्रीडा ममाभूत् कुजनप्रसङ्गद तज्जन्म दिग्यो महदामवद्यकृत् गोत्रं त्वदीयं भगवान् वृषध्वजो दाक्षायणीत्याग यदा सुधुर्मनाकां व्यपेदनर्मस्तिमाशु तद्यहं व्युत्साक्ष्य एतत् कुणपं त्वजङ्गदहं मैत्रेय उवाच इत्युद्धरे दक्षमनूद्य शत्रुघ्न् क्षिदाबुदीचिं निशसादसान्दवात् स्पृष्ट्वा जलं पीददुकूलसंवृता निमील्यद्यग्गोगपथं समाविशत् कृत्वा समानावविलौजितासनां सोदानमुत्थाप्य च नाभिचक्रतः शनैर्हृदि स्थाप्य धियोरसि स्थितं कण्डोद्भ्रुवोर्मध्यमधिनिन्ददानयत् एवं स्वदेहं महदामहीयसा मुहुः समारोपितमङ्गमादराल् जिहासति दक्षरुषा मनस्विनी ददारगात्रेष्वनिलाग्निधारणां ततः स्वभर्तुश्चरणाम्बुजासवं जगद्गुरो चिन्तयदि च पापरं ददर्श देहो हतकल्मषः सति सद्यः प्रज्ज्वालसमाधिजाग्निनां तत्पश्यतां खे भुवि चाद्भुतं महत् हाहेदिवादः सुमहानजायत हन्तप्रिया दैवतमस्य देवी जघावसून्केन सदि प्रकोपिताम् अहो अनात्म्यं महदस्य पश्यतां प्रजापतेर्यस्य चराचरं प्रजाकां जहावसून्यद्विमद आत्मजा सति मनस्विनी मानमभीक्षणमहदीम् स अयं दुर्मर्शन हृदया ब्रह्मदृग् च लोक अपकीर्तिं महतीमवाप्स्यति यदङ्गजां स्वां पुरुषद्विडुद्यतां न प्रत्यक्षेदन्मृदय अपराधतः वदत्येवं जने सत्या दृष्ट्वा सुत्यागमद्भुतं दक्षं तत्पार्षदाहन्तुम् उदत्तिष्ठन्नुदायदाः तेषामापततां वेगं निशाम्य भगवान् भृगुः यज्ञघ्नेन जजुषा दक्षिणाग्नौ जुहावः अध्वर्युणो हूयमाने देवा उल्पेदुरोजसां ऋभवो नाम तपसा सोमं प्राप्ता सहस्रशः तैरलाता युद्धैः सर्वे प्रमथासख गुह्यकाः हन्यमानादिशो भेजुर् उषद्भिर्ब्रह्म तेजसा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे सतीदेहोत्सर्गो नाम चतुर्थोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।